श्रीभगवानुवाच। सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम। देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। श्री भगवान् उवाच। सुदुर्दर्शनम् इदं रूपं दृष्टवान् असि यत् मम। देवाः अपि अस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। श्रीभगवानुवाच। श्रीभगवानुवाच। सुदुर्दर्शमिदं रूपं सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम। दृष्टवानसि यन्मम। देवा अप्यस्य रूपस्य देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। नित्यं दर्शनकाङ्क्षिणः। सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम। सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम। देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम। देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम।